ओम मुनित्रयं नमस्कृत्य सूक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र कारकप्रकरणं पठन्तः स्मः। प्रकरणस्य अस्माकं क्रमे तत्र सप्तत्रिंशः पाठः गतपाठः प्रवृत्तः। अस्मिन् सप्तत्रिंशे पाठे आदौ तावत् अस्माभिः सप्तम्यधिकरणे च इति सूत्रस्य व्याख्यागतः विशेषः कश्चन दृष्टः। तत्र नाम सामीपिकम् औपश्लेषिकं नाम समीपे श्लेषः उपनाम समीपे श्लेषः नाम सम्बन्धः तत्कृतम् औपश्लेषिकं नाम सामीपिकम् एव आधारत्वम् औपश्लेषिकशब्देन अत्र विवक्षितं वर्तते। भाष्यादिग्रन्थानाम् इदमेव स्वारस्यं वर्तते इति तत्र उद्ग्रन्थस्थाः विचाराः उद्ग्रन्थस्थान् विचारांश्च आदाय कश्चन विमर्शः अस्माभिः कृतः। ततः तस्येन् विषयस्य कर्मण्युपसङ्ख्यानम् इति वार्तिकम् अस्माभिः पठितं। तत्र नाम तत्प्रत्ययान्तः तादृशः शब्दः यः इन्नन्तः भवति, तस्य तत्प्रत्ययान्तस्य यत् कर्म तस्मिन् कर्मणि सप्तमी विभक्तेः उपसङ्ख्यानं वक्तव्यम्। अधीति व्याकरणे व्याकरणम् अधीतवान् इति अर्थो भवति इति तत्र उक्तम्। ततः तत्र अधीतम् अनेन इति अस्मिन् विग्रहे इष्टादिभ्यश्च इति पठिष्यमाणेन सूत्रेण कर्तरि इनि प्रत्ययः भवति इति पठितं। साधुसाधुप्रयोगे च इति वार्तिकं ततः अग्रे अस्माभिः पठितं। साधु असाधु इति एतत् शब्दद्वये अपि एतत् शब्दद्वययोगे अपि सप्तमी विभक्तिः भवति इति पठितं। साधुः कृष्णः मातरि असाधुर्मातुले इति एवम् उदाहरणद्वयं दृष्टं। ततः निमित्तात् कर्मयोगे इति वार्तिकान्तरं दृष्टं। निमित्तमिह फलम् इति उक्तं। योगशब्देन च संयोगसमवायात्मकत्वम् अत्र ग्राह्यं। नाम संयोगः अपि अत्र गृह्यते, समवायः अपि अत्र गृह्यते इति। केचन तु अवयवावयविनोः कश्चन विशिष्टः संयोगः नाम सामीप्यम् अथवा सम्बन्धविशेषः समवायाख्यः स एव अत्र गृह्यते इत्यपि प्रतिपादयन्ति। परन्तु यदा व्याख्यानादिकम् अस्माभिः पठितं तदा हरदत्तेन यद् उदाहरणम् उपस्थापितम्, अपि च तत्र अन्यानि च उदाहरणानि अस्माभिः यदा दृष्टानि तत्र केचन अन्येपि प्रयोगाः साधिताः दृष्टाः, तदा तत्र संयोगसमवायस्यापि तत्र आश्रयणं कृतं। यथा सीम्नि पुष्कलको हतः इत्यत्र पुष्कलकेन कर्मणा सीम्नः संयोगः बोध्यः इत्युक्तम्। अतः अन्यत्र तु चर्मणि द्विविनं हन्ति दन्तयोर्हन्ति कुञ्जरम् इत्यत्र तु समवायः एव भवति, समवायसम्बन्धः एव भवति इति अस्माभिः तत्र पठितम्। एवं ततः क्रमशः उदाहरणानि अस्य वार्तिकस्य दृष्टानि। ततश्च प्रत्युदाहरणम् अपि अत्र दृष्टं। वेतनेन धान्यं लुनाति इति। ततः यस्य च भावेन भावलक्षणम् इति
अग्रिमं सूत्रम् अस्माभिः पठितम्। अत्र यस्य क्रियया क्रियान्तरं लक्ष्यते ततः सप्तमी विभक्तिः भवति इति अस्माभिः सूत्रस्य अर्थः दृष्टः। ततः गोषु दुह्यमानासु गतः इति उदाहरणं दृष्टं। तत्र च एकं वचनं भाष्यस्थं दृष्टम् अर्हाणां कर्तृत्वे अनर्हाणाम् अकर्तृत्वे तद्वैपरीत्ये च इति। तस्य च तत्र अर्थाः दृष्टाः। सत्सु तरत् नैव उदाहरणानि दृष्टानि। सत्सु तरत्सु असन्तः आसन्ते, असत्सु तिष्ठत्सु सन्तस्तरन्ति, सत्सु तिष्ठत्सु असन्तस्तरन्ति, असत्सु तरत्सु सन्तस्तिष्ठन्ति इति एवं अस्य वचनस्य चतुर्धा व्याख्यानं भवति। चतुर्धा व्याख्यानम् अनुसृत्य अस्माभिः अत्र चत्वारि उदाहरणानि पृथक् पृथक् दृष्टानि। किञ्च तत्त्वबोधिन्याम् इदमपि तत्र प्रतिपादितं यत् यस्य च भावेन भावलक्षणम् इति सूत्रेण एव सिद्धे इदं वार्तिकं तावत् व्यर्थमेव इत्युक्तम्। आम्, एतावान् विषयः एव अस्माभिः गते पाठे तत्र पठितः। गतपाठस्य अन्ते व्याख्यायाः पङ्क्तयः याः पठिताः ताः एकवारम् आवर्तयामः। तत्रोक्तम् अत्र यदवश्यं पुनः पुनर्लक्ष्यज्ञापकं तदेव न लक्षणं किन्तु सकृज्ञापकमपि यथा यङ्कमण्डलुपाणिं भवानद्राक्षीत् स छात्रः यद्यपि सकृदसौ कमण्डलुपाणिर्दृष्टः तथापि तस्य कमण्डलुर्लक्षणं भवत्येवेति प्रकृतसूत्रे भाष्ये स्पष्टम्। उदिते आदित्ये जुहोतीत्यत्र तु सामीपिकम् अधिकरणत्वं सप्तम्यर्थः। उदितादित्यसमीपकाले इत्यर्थः। आदित्योदयोत्तरसमीपकाले इति प्रतिवसन्नोऽर्थः। उपरागे स्नायात् इत्यत्र तु उपरागपदेन उपरागाश्रयकारो लक्ष्यते इति अधिकरणसप्तम्येव अन्यत्र अधिकरणसप्तमी एव इति अन्यत्र विस्तरः इति एतावान् पर्यन्तः च भागः व्याख्यायाः अस्माभिः गते पाठे पठितः। अयं 37 पाठः कारकप्रकरणस्य गतपाठः अभूत्। अधुना तावत् अस्माकं क्रमे कारकप्रकरणस्य अस्य 38 पाठस्य आरम्भः तत्र भवति। समीचीनम्। आम्, तत्र अधुना अस्माभिः अग्रिमं सूत्रम् अत्र पठनीयं वर्तते। अग्रिमं च सूत्रं भवति एवं व्याख्याता कथयति, मूलेपि अस्ति, षष्ठी चानादरे इति। षष्ठी इति प्रथमान्तं भवति, अनादरे इति सप्तम्यन्तं भवति, सप्तमी विभक्तेः एकवचनान्तं भवति। तत्र प्रकृतसूत्रं प्रति किं किम् अनुवर्तते तद्द्रष्टव्यम्। अस्तु, व्याख्याता किं कथयति इति आदौ पश्यामः। कथयति चात् सप्तमीत्यनुकृष्यते। कुतः सप्तम्यधिकरणे च इति एवं खलु। कथयति अग्रे अनादरे इति विषयसप्तमी। षष्ठी च अनादर इति विषयसप्तमी वर्तते इति भावः। अनादरे गम्यमाने इति, न तु अनादरशब्दे परतः इति भावः। कथयति यस्य चेति पूर्वसूत्रम् अनुवर्तते। यस्य च भावेन भावलक्षणमिति समग्रमपि सूत्रमत्र अनुवृत्त्या लभ्यते। कथयति अनादरे नाम सूत्रस्य अर्थं सरलैः वचोभिः व्याख्याता कथयन्नस्ति। कथयति अनादरे गम्यमाने सति यस्य क्रियया क्रियान्तरं लक्ष्यते ततः षष्ठी सप्तमी च इत्यर्थः। अनादरः गम्यमानः स्यात्।
अन्यत् सर्वमपि पूर्वसूत्रेण यदुक्तं तद्वदेव अत्रापि भवति। नाम क्रियया क्रियान्तरं यदा लक्ष्यमाणं भवति तदा, परन्तु अनादरे गम्यमाने अपि एषा नाम षष्ठी सप्तमी च, नाम षष्ठीविभक्तिः विकल्पेन भवति, पक्षे सप्तमी अपि भवति इति भावः। सम्यक्। ततः कथयति फलितमाः इति। नाम सूत्रार्थं किम् अत्र लभ्यते तत् कथयति। अनादराधिकः इति मूले अवलोकने अनादराधिक्ये क्वचित् अनादराधिके इत्यपि पाठः दृश्यते। बालमनोरमानुसारं तु अनादराधिके इत्येव पाठः वर्तते, यतोहि सः अनादराधिक्य इति न लिखति, अनादराधिक इति लिखति। सम्यक्। अतः कथम् अनादराधिक्ये भावलक्षणे षष्ठीसप्तम्यौ स्तः। सम्यक्। षष्ठीविभक्तिः सप्तमीविभक्तिः चापि भवति इति भावः। सम्यक्। तदेति अनादरः अधिकः यस्मात् इति विग्रहः इत्युच्यते। कस्य अनादर इति शब्दस्य ततः उदाह्रियते अधुना। रुदति रुदतः वा प्राव्राजीत् इति। रुदति रुदतः वा कथयति कदा सन्न्यस्तवान् इति प्रश्ने उत्तरमिदं। नाम अमुकः जनः, यः कोऽपि जनः, सः कदा सन्न्यासं कदा स्वीकृतवान् इति प्रश्ने जाते इदम् उत्तरं भवति। सम्यक्। कथयति अत्र लक्षकत्वं षष्ठीसप्तम्योः अर्थः इति अस्ति खलु। लक्ष्यं भिन्नं वर्तते, लक्षकं भिन्नं वर्तते। सम्यक्। येन लक्ष्यते तल्लक्षकं, तद्भावः लक्षकत्वम्। कथयति अनादरविशिष्टं प्रव्रजनं धात्वर्थः। प्राव्राजीत् लुङ्लकारः वर्तते, व्रजधातोः प्र उपसर्गपूर्वकतया प्राव्राज नाम तदेव। रुदन्नस्ति कोऽपि, रुदति वा अस्ति, अथवा अपत्यादिषु कश्चन बालः वा पुत्रः वा पुत्री वा रोदनं करोति, तथापि रोदनादिकं सर्वं न परिगणयति। किं वा त्वं मम पुरतः किमपि न, अहं तु त्वामपि त्यक्त्वा गच्छामि, इदानीम् अहं मोहरहितः जातः अस्मि, मोहविषय एव मम जीवने नास्ति सुतराम् इति। कथयति षष्ठीसप्तम्यौ तात्पर्यग्राहिके अनादरश्च लक्षकक्रियाश्रयपुत्रादिविषयः वर्तमानरोदनक्रियाविशिष्टपुत्रादिज्ञाप्यम् अनादरविशिष्टं प्रव्रजनम् इत्यर्थः। विशिष्टया शैल्या अर्थं कथयन्नस्ति तावदेव। फलितमाः रुदन्तं पुत्रादिकं, मूले पश्यन्तु, रुदन्तं पुत्रादिकम् आदिशब्देन कलत्रादिकमपि तत्र अन्तर्भावनीयम्। रुदन्तं पुत्रादिकम् अनादृत्य सन्न्यस्तवान् इत्यर्थः। तेषाम् अनादरं कृत्वा सन्न्यासं गृहीतवान् इति अर्थः। सम्यक्। इति अस्ति अत्र कश्चन विशेषः। समीचीनम्। ततः अग्रे अग्रिमं सूत्रमधुना पठामः। सूत्रमस्ति अग्रे स्वामीश्वराधिपतिदायादसाक्षिप्रतिभूप्रसूतैश्च इत्यस्ति। तत्र स्वामीश्वराधिपतिदायादसाक्षिप्रतिभूप्रसूतैः इति एकं पदं भवति। एवं तृतीयाविभक्तेः बहुवचनान्तं भवति। सम्यक्। च इति अव्ययपदं भवति। कथं विग्रहः? स्वामी च ईश्वरश्च अधिपतिश्च दायादश्च साक्षी च प्रतिभूश्च प्रसूतश्च। स्वामीश्वराधिपतिदायादसाक्षिप्रतिभूप्रसूताः तैः
स्वामीश्वराधिपतिदायादसाक्षित् प्रतिभूप्रसूतैः सम्यक् तृतीयाविभक्तेः बहुवचनान्तम् इदं भवति। च इति अव्ययपदं भवति। आम्, प्रकृतसूत्रं प्रति षष्ठीजानादरे इत्यतः षष्ठी इत्यनुवर्तते, सप्तम्यधिकरणे च इत्यतः सप्तमी इत्यनुवर्तते। व्याख्याता किं कथयति पश्यामः। चकारेण तद् उभयनुकर्षणादिति भावः षष्ठीसप्तम्यो अर्थः कृतः खलु मूले पश्यन्तु। एतैः सप्तभिः योगे सप्तशब्दाः पठिताः वर्तन्ते खलु। एतैः योगे अथवा एतेषां शब्दानां योगे सप्तमी अपि च षष्ठी विभक्तिः अपि भवति इति इत्युक्तं। व्याख्याता कथयति ननु शेषषष्ठ्यैव सिद्धे किमर्थम् इह षष्ठीविधानम् इत्यतः। शेषषष्ठ्या एव सिद्धिः जायते, तर्हि प्रकृते षष्ठीविधानं कुतः, किमर्थम् इत्यतः किमाह षष्ठ्यामेवेति मूले पश्यन्तु। षष्ठ्याम् एव प्राप्तायां पाक्षिकसप्तम्यर्थं वचनं, नाम षष्ठी एव प्राप्ता भवति अत्र एतेषां योगे सम्बन्धत्वात्। पक्षे सप्तमी अपि भवतु इत्येतदर्थम् इदं वचनमिति भावः। गवाङ्गोषु वेति पश्यन्तु मूले। गवाङ्गोषु वा स्वामी इति गोसम्बन्धीत्यर्थः। गवाङ्गोषु वा ईश्वरः, गवाङ्गोषु वा अधिपति, द्वितीयः शब्दः ईश्वरशब्दः अस्ति, तस्य उदाहरणं व्याख्याता कथयन् अस्ति। गवाङ्गोषु वा स्वामी कोऽर्थः, नाम गवां स्वामी एषः इति भावः। गवाङ्गोषु वा ईश्वरः नाम गवाम् ईश्वरः नाम तेषां पालनकर्ता। गवाङ्गोषु वा दायादः इत्युच्यते। को नाम दायादः, स्वामीश्वराधिपति नाम अधिपति इत्यस्यापि उदाहरणं मूले नास्ति, व्याख्यात्रा दत्तं किं गवाङ्गोषु वा अधिपतिः, ततः दायादः गवाङ्गोषु वा दायादः इत्यस्ति अग्रे, एवं खलु। दायादो नाम कः, परन्तु अधिपतिशब्दानन्तरं दायादशब्दे एव अस्ति मूले। दायादो नाम कः कथयति पुत्रादिभिः गृहीतुं योग्यः पित्राद्यर्जित धनांशो दायः इत्युच्यते। तम् आदत्ते इति दायादः, तम् आदत्ते नाम स्वीकरोति इति दायादः कथयति। आतोनुपसर्गे कः इति कविदहु अनुपसर्गग्रहणे सत्यपि अतएव निपातनात् कः, निपातनात् कप्रत्ययः अत्र भवति इति भावः, निपातनवशादेव, एवं खलु इत्यस्ति, एवं खलु कथयति। आतोनुपसर्गे कः इति खलु कविदहु अनुपसर्गग्रहणे सत्यपि, नाम उपपदत्वेन उपसर्गः न स्यात् कोऽपि, एवं खलु इति वा। नाम समासवृत्तिः अत्र भवति, वस्तु समाससन्दर्भे चर्चा वर्तते। आदौ कः इति कविदहु अनुपसर्गग्रहणे सत्यपि, तर्हि अनुपसर्गः यदि न गृह्येत तर्हि दायाद् इत्यत्र दायशब्दः अस्ति खलु, तत्र उपसर्गस्तु नास्ति एव ग्रहणे सत्यपि अतएव निपातनात् कः, नाम निपातनवशादेव अत्र कप्रत्ययः निपात्यते। परन्तु किमुच्यते आतोनुपसर्गे कः, नाम आकारान्तः धातुः अपेक्षितः इति एकं। तदनन्तरम् अनुपसर्गे उपपदे आकारान्तेभ्यः अनुपसर्गेभ्यः कर्मण्युपपदे कप्रत्ययो भवति इत्युच्यते। तर्हि अत्र कथं विग्रहः क्रियते, तम् आदत्ते, एवम् अस्तु सम्यक्, आदत्ते दायादः, दाय इति उपपदे ततः आङ् इति उपसर्गः अपि वर्तते। तदा खलु दायादः इति सिद्ध्यति, अन्यथा दायदः इति सिद्ध्येत् वा न वा। अतः सम्यक् उक्तं, नाम आतोनुपसर्गे कः इत्यनेन तर्हि
दाधातोः पूर्वम् आ इति उपसर्गः अत्र उपयुज्य पठ्यते अथवा उपयुज्यते प्रयुज्यते तर्हि कथं वा कप्रत्ययः स्यात्? न खलु स्यात्। आतोऽनुपसर्गे कः इत्यनेन तत्र प्रत्ययस्य प्राप्तिरेव न स्यात्। प्राप्तिरेव न स्यात् तर्हि दायादः इति रूपं कथं वा सिद्ध्येत् इति चेत् तदर्थमेव अत्र उक्तम् अतैव निपातनात् कप्रत्ययः दायादशब्दे इति भावः। पित्राद्यर्जितधनांशः आदत्ते, दायम् आदत्ते अर्थात् स्वीकरोति खलु, सः दायादः इति भवति। अतः किमुक्तं, किम् उदाहरणं तत्र दत्तं, गवां गोषु वा दायादः इति। गवां दायादः एषः वर्तते। पित्रादिभिः गावः अर्जिताः, तेषां दायादः एषः, नाम तत् स्वीकरोति, तद् आदत्ते यः सः वा न वा इति अस्ति विशेषः। तर्हि गोसम्बन्धिदायादित्यर्थः। अस्तु, गवाञ्च दाने अन्वयः अस्मिन्नेव उदाहरणे नित्यसाकाङ्क्षत्वात् वृत्तिः। एवं खलु, अत्र नित्यसाकाङ्क्षत्वात् वृत्तिः नाम काचित् वृत्तिः अत्र वर्तते, समासवृत्तिः अत्र वर्तते इति भावः। पदानां मितः काचित् आकाङ्क्षा वर्तते, आकाङ्क्षाविशेषः साकाङ्क्षत्वं वर्तते इति भावः। अग्रे गच्छति, गवात्मकस्य अंशस्य आदाता इति फलितोऽर्थः इति सः अर्थः अस्माभिः स्पष्टीकृतेव। अग्रे गच्छति, यस्मादधिकं यस्य चेश्वरवचनम् इति तत्र सप्तमी इति सूत्रभाष्ये तु दायादशब्दः स्वामिपर्यायः इति स्थितं, तत्र एवमस्ति। सम्यक्, दायाद साक्षी, अग्रिमशब्दः साक्षी अस्ति खलु। तर्हि दायादसाक्षी प्रतिभूप्रसूतैश्च, प्रतिभूप्रसूतैश्च, तर्हि साक्षिसम्बद्धम् उदाहरणं तु व्याख्यातापि न कथयति। मूलेपि गवाङ्गोषु इति एव अग्रे दृश्यते। तर्हि प्रकृते साक्षी इति एतद् सम्बद्धम् उदाहरणं तु मूले अहं न पश्यन्नस्मि। मूले तु तदेव गवाङ्गोषु वा स्वामी, गवाङ्गोषु वा प्रसूतः, गा एव अनुभवितुं जात् इत्यर्थः। तत्तु अग्रिमविषयस्य, अग्रिम उदाहरणस्य सन्दर्भे वर्तते। वस्तु मूलं यदि पश्यामः तर्हि साक्षिविषयमादाय न दृश्यते खलु उदाहरणं। तत्र गोविन्दाचार्यमहोदयः उदाहरति, व्यवहारस्य व्यवहारे वा साक्षी इति। एवं खलु, प्रमाणपुरुषत्वेन मम पुरतः अयं व्यवहारः जातः, मम पुरतः इदं दानादानं सर्वं प्रवृत्तम्, एतादृशं यस्य पुरतः क्रियते, यः तद्दृष्टवान् भवति, यतः साक्षित्वेन उच्यते। खलु, साक्षी प्रतिभू इति अस्ति खलु अग्रे, तत्रापि उदाहरणं मूले न दृश्यते, न च व्याख्यात्रा प्रदत्तम्। गवाङ्गोषु वा प्रतिभूः इति। प्रतिभूः नाम किमपि प्रदाय किमपि द्रव्यं स्वीकरोति तत् स्थाने। अस्माभिः किमपि प्रदत्तं चेत् अस्माभिः तस्मात् स्थानात् किमपि यदि स्वीक्रियते तर्हि तत् प्रतिभूः इत्युच्यते इत्यस्ति। अग्रे प्रसूतशब्दः यः अन्तिमः पठितः वर्तते सूत्रे, तस्य एकम् उदाहरणं कथयति मूले, किं गवां गोषु वा प्रसूतः, कथयति गोसम्बन्धी इत्यर्थः। सम्बन्धश्च भोक्तृत्वरूपः, तदाह गाः एवेति, गाः एव अनुभवितुं जातः। गौसम्बन्धी यः अनुभवः वर्तते, तादृश अनुभवस्य स्वीकाराय एव यः उत्पन्नः वर्तते, यः प्रसूतः वर्तते, यः जातः वर्तते, सः अत्र गवाङ्गोषु वा प्रसूतः अवगन्तव्यः। एवम् अत्र उदाहरणस्य
अर्थः अवगन्तव्यः इति भावः। एवमस्ति। कथयति तदा हगाः एवेति कथयति एव शब्दात् महिषादिव्यावृत्तिः। महिषाणाम् अत्र ग्रहणं न भवति इति भावः इत्यस्ति। नाम महिषाणां महिषेषु वा प्रसूतः इति न वक्तुं शक्नुमः। यदि गवां ग्रहणं कृतं तर्हि गाः एव अनुभवितुं जातः उत्पन्नः। गोसम्बन्धी अनुभवः च कीदृशोऽपि भवितुम् अर्हति। तेषां पालनं वा, तेषां क्षीरादीनां दोहनेन आत्मनः पोषणं वा, एवं रीत्या तेषां माध्यमेन, तेषां गोमयादीनां विक्रयणेन धनार्जनं वा, एवं खलु इत्यस्ति विषयः। इति एतत् सूत्रगतः कश्चन विशेषः भवति। अधुना वयम् अग्रिमं सूत्रं पठामः। अग्रे सूत्रं वर्तते एवम्। आयुक्त, मूले पश्यामः, आयुक्तकुशलाभ्यां च सेवायाम् इत्यस्ति। एवं खलु। तर्हि सूत्रस्य पदच्छेदः द्रष्टव्यः। आयुक्तकुशलाभ्यां पञ्चमी विभक्तेः द्विवचनान्तं पदं भवति। च इति अव्ययपदं भवति। आसेवायाम् इति सप्तम्यन्तं पदं भवति इत्यस्ति। प्रकृतसूत्रं प्रति षष्ठी चानादरे इत्यतः षष्ठी इत्यनुवर्तते। सप्तम्यधिकरणे च इत्यतः सप्तमी इति चानुवर्तते। सम्यक्। अग्रे गच्छति। आसेवापदं व्याचष्टे मूले पश्यामः। आसेवा इत्यपि अस्ति खलु। आदौ सूत्रार्थं पश्यामः। किमुक्तं मूले? आभ्यां योगे, नाम आयुक्तकुशल इति शब्दद्वययोगे षष्ठी सप्तम्यौ स्तः तात्पर्ये अर्थे। षष्ठी सप्तम्यौ भवतः तात्पर्ये अर्थे गम्यमाने इति अर्थः। सम्यक् इत्यस्ति। कथयति? आसेवापदं व्याचष्टे तात्पर्ये इति। नाम आसेवा शब्दस्य अर्थः कः? तात्पर्यम्, औत्सुक्ये इत्यर्थः। नाम तात्पर्यमपि, नाम तात्पर्यशब्देनापि किमत्र ग्राह्यम् औत्सुक्यम् इति ग्राह्यम्। तत्र कोशप्रामाण्यमपि ददाति। किं? तत्परे प्रसितासक्ताविष्टार्थोद्युक्त उत्सुकः इत्यमरः। तत्र औत्सुक्यार्थः गृहीतः वर्तते वस्तुतः आसेवा शब्दद्वारा इति भावः। आयुक्तपदं व्याचष्टे व्यापारित इति। आयुक्तः व्यापारितः एवं खलु। परन्तु पूर्वं तु आसेवापदस्य शब्दः उक्तः। इदानीम् आयुक्तपदस्य अर्थः उच्यते। व्यापारितः, आयुक्तः नाम व्यापारितः इति भावः। कोऽर्थः? प्रवर्तित इत्यर्थः इत्यस्ति। अग्रे कथयति। आयुक्तः कुशलो वेति। मूले पश्यन्तु। आयुक्तः कुशलो वा हरिपूजने हरिपूजनस्य वा, अर्थात् वाक्यद्वयं भवति। आयुक्तः हरिपूजने इति एकं वाक्यम्, आयुक्तः हरिपूजनस्य इति द्वितीयं विकल्पेन द्वितीयं वाक्यं, तृतीयम् इदानीं कुशलयोगे कुशलः हरिपूजने इति तृतीयं वाक्यं, चतुर्थं कुशलः हरिपूजनस्य इति। एवं रीत्या चत्वारि वाक्यानि भवन्ति। सम्यक्। हरिपूजनविषये आयुक्तः प्रवर्तित इत्यर्थः इत्यस्ति।
कथयति अग्रे अत्र वैषयिकाधिकरणत्वविवक्षायां सप्तम्याम् एव प्राप्तायां सम्बन्धमात्रविवक्षायां तु षष्ठ्याम् एव प्राप्तायां वचनम् इति भावः। ततः कथयति आयुक्तो गौरिति प्रत्युदाहरणं प्रायः मूले पश्यामः। आसेवायां किम् आयुक्तो गौः शकटे आङ् ईषदर्थे युज्रियोगे तदाह ईषद्युक्तः इत्यर्थः। तस्य अर्थः उक्तः खलु मूले एव। आयुक्तः गौः शकटे नाम ईषद्युक्तः इत्यर्थः, नाम किञ्चिदिव तत्र नियोजितः, किञ्चित् दूरं यावदेव गन्तव्यं तत्र गत्वा कानिचन वस्तूनि त्यक्त्वा अथवा प्रापय्य आगन्तव्यानि शकटे नियोज्य इति किञ्चिदिव तस्य नियोजनं तत्र कृतं वर्तते। अथवा तद् शकटे किञ्चिदिव आयुक्तः एषः वर्तते गौः, नाम सम्यक्तया निपुणः नास्ति, किञ्चिदिव योजितः वर्तते। अत्र तादृशकुशलार्थः अथवा नैपुण्यार्थः अथवा औत्सुक्यार्थः गम्यमानः न भवति इति भावः। समीचीनम् इति कश्चन एतत् सूत्रगतः विशेषो भवति। सम्यक्। इदानीं वयम् अग्रिमं सूत्रं पठामः। अग्रे सूत्रं भवति यतश्च निर्धारणम् इति इत्यस्ति। तत्र यतः इति एकं पदं भवति, च इति अपरं पदं भवति, निर्धारणमिति तृतीयं, यतः इति अव्ययम् अस्ति, तसि प्रत्ययान्तं। च इति अपि अव्ययं भवति, निर्धारणम् इति तु प्रथमान्तं भवति। एवमस्ति। प्रकृतसूत्रं प्रति षष्ठी जानादर इत्यतः षष्ठी इत्यनुवर्तते, सप्तम्यधिकरणे च इत्यतः सप्तमी इति च अनुवर्तते। सम्यक्। तत्र कथ्यते अग्रे जातिगुणेति। मूले पश्यन्तु किमुक्तं, जातिगुणक्रियासंज्ञाभिः समुदायात् एकदेशस्य पृथक्करणं निर्धारणम्। आदौ निर्धारणं कथं नाम निर्धारणं कथं भवति, निर्धारणस्य कः प्रकारः इत्युच्यते। जातिगुणक्रियासंज्ञाभिः, जातिवाचकाः संज्ञाः भवन्ति, गुणवाचकाः संज्ञाः भवन्ति, क्रियावाचकाः संज्ञाः भवन्ति। समुदायात् एकदेशस्य पृथक्करणं, नाम समुदायः वर्तते, तस्मात् समुदायात् एकस्य देशस्य कस्यचित् पृथक्करणं निर्धारणम् इत्युच्यते। सम्यक्। निर्धारणं यतः नाम यस्मात्, ततः षष्ठीसप्तम्यौ स्तः इति, नाम यस्मात् समुदायात् निर्धारणं कर्तव्यं वर्तते, ततः षष्ठीसप्तम्यौ भवतः इत्युच्यते। सम्यक्। कथयति व्याख्याता यतः इति ततः इति पञ्चम्यर्थे तसिः। सम्यक्। तस्मात् समुदायात् एकदेशस्य जातिगुणक्रियासंज्ञाभिः पृथक्करणं स्वेतरव्यावृत्तधर्मविशेषवत्वबोधनं निर्धारणशब्दवाच्यं गम्यते। तस्मात् षष्ठीसप्तम्यौ इत्यर्थः। तस्मात् शब्दात् इति भावः। उदाहरणे इतोपि स्फुटी भविष्यति। अत्र स्वशब्देन एकदेशः उच्यते, तत्र जात्या पृथक्करणमुदाहरति, नृणान् नृषु वेति इति इत्यस्ति। नृणान् नृषु वा ब्राह्मणश्रेष्ठः इति। तर्हि पश्यन्तु, समुदायः वर्तते, केषां वर्तते, नृणां वर्तते। तेषु ब्राह्मणः यः वर्तते सः श्रेष्ठः वर्तते, तपस्वी भवति। अतः यद्यपि सर्वेपि उत्तमाः, ब्राह्मणस्तु श्रेष्ठः। अतः अत्र षष्ठी अपि भवति, सप्तमी अपि भवति इति भावः। सम्यक्।
व्याख्यातगति नृशब्दः मनुष्यसमुदाये वर्तते उद्भूतावयवभेदविवक्षायां बहुवचनम् इत्यस्ति। नाम नृणाम् इति बहुवचनं खलु पुरी उक्तं। तत्र वस्तुतः समुदाये भवति, समुदायस्तु एकवचने एव खलु व्यवह्रियते। अतः नरः इति एकत्वमेव कुतः नोच्यते, मानवः इत्युच्यते, तद् नरः इति एकत्वमेव कुतः नोच्यते चेत् उद्भूतावयवभेदविवक्षायां, नाम तस्य समुदायस्य यावन्तः अवयवाः वर्तन्ते तेषां ते अवयवाः पृथक् पृथक् रीत्या उद्भूताः भवन्ति, उत्पन्नाः भवन्ति अथवा सन्ति इति एतादृशविवक्षायां बहुवचनम् अपि प्रयुज्यते इति भावः। नृणाम् इति अथवा मानवानाम् इत्यपि खलु वयं प्रयुञ्जमहे। कथयति द्विज इति तु जात्यभिप्रायम् एकवचनम् इत्युच्यते इत्यस्ति। द्विजः इति तु अन्यत्र वर्तते। अस्तु, कथयति षष्ठीसप्तम्योः अवयवावयविभावः सम्बन्धः अर्थः उदाहृतनिर्धारणविषयत्वरूपश्च। षष्ठीसप्तम्योः अर्थः अत्र उच्यमानः वर्तते। सम्यक् कथयति ततश्च मनुष्यसमुदायैकदेशभूतो द्विजः स्वेतरव्यावृत्तश्रैष्ठ्यरूपधर्मक इत्यर्थः इत्युच्यते इत्यस्ति भावः। मनुष्यसमुदायैकदेशभूतः कः? द्विजः। द्विजः नाम सः ब्राह्मणः इति भावः। स्वेतरव्यावृत्तश्रैष्ठ्यरूपधर्मकः, नाम शैष्ठ्ये अन्येषां व्यावर्तनं करोति, स्वयं सः नाम तेषु सः श्रेष्ठः वर्तते इति भावः। गुणेषु तर्हि एतावत् पर्यन्तम् एतत् जातौ पृथक् करणम् उदाहृतम्। इदानीं गुणेषु पृथक् करणम् उदाहरति। कथयति गवां गोषु वा कृष्णा बहुक्षीरा। कृष्णा इत्यस्ति, कृष्णशब्दः गुणवाचकः खलु। गोसमुदायैकदेशभूता कृष्णा गौः स्वेतरव्यावृत्तबहुक्षीरत्वरूपधर्मिका इत्यर्थः खलु। किमपि नास्ति, नाम बहवः गावः सन्ति, तत्र एषा कृष्णा गौः या वर्तते सा कृष्णा गौः एषु गोषु अथवा एषां गवां बहुक्षीरा वर्तते इति भावः। बहु क्षीरं यस्याः बहुक्षीरा, एवं खलु इति कश्चन विशेषः। अधुना कथयति क्रियापृथक्करणम् उदाहरति। गच्छतां गच्छत्सु वा धावन् शीघ्रः इति। अत्र गच्छन्तः सन्ति केचन, गच्छतां गच्छत्सु वा शत्रन्तः प्रयोगः अस्ति। धावन्, यः धावन् वर्तते सः शीघ्रः वर्तते। जनाः सामान्येन गच्छन्तः सन्ति, येषु गच्छत्सु यः धावन् वर्तते सोऽयं शीघ्रः वर्तते इति भावः। कथयति गच्छत्समुदायैकदेशभूतो धावन् स्वेतरव्यावृत्तशैघ्र्यधर्मक इत्यर्थः इत्युच्यते। सम्यक् इति संज्ञया पृथक्करणमुदाहरति। कथयति छात्राणामिति मूलभूतं छात्राणां छात्रेषु वा मैत्रः पटुः। अत्र मैत्रः इति काचित् संज्ञा वर्तते। कथयति नाम विशिष्टया शैल्या अर्थं कथयति छात्रसमुदायैकदेशभूतः मैत्रन्नाम यस्य सः मैत्रनाम स्वेतरव्यावृत्तपटुत्वधर्मक इत्यर्थः। स्वस्मात् इतरः यः वर्तते तस्य व्यावृत्तिं करोति, तादृशव्यावृत्तिपटुत्वधर्मकः अयं मैत्रः वर्तते इति भावः। सम्यक् सरलतया
कथयामश्चेत् मैत्रः यः वर्तते सः सर्वेषु छात्रेषु पटुः वर्तते, अथवा विद्यमानाः ये छात्राः अस्माकं पुरतः उपविष्टाः सन्ति तेषु एषः मैत्रः पटुः वर्तते इति भावः इति कश्चन विशेषः अत्र भवति। सम्यक् ततः अग्रे उच्यते। अग्रे सूत्रं वर्तते। अस्मिन् सूत्रे तु एतावान् विशेषः सम्पन्नः। अग्रे वर्तते पञ्चमी विभक्ते इत्यस्ति। तर्हि सूत्रस्य पदपरिचयमादौ प्राप्नुमः। पञ्चमी इति प्रथमान्तं पदं भवति। प्रथमाविभक्तेः एकवचनान्तमस्ति। विभक्ते इति सप्तम्यन्तं पदं भवति। सप्तमी विभक्तेः एकवचनं वर्तते विभक्त इति शब्दस्य। एवं खलु? तत्र यतश्च निर्धारणम् इति समग्रमपि सूत्रम् अनुवर्तते। कथयिष्यति अग्रे। आदौ कथयति व्याख्याता भावे ततः पूर्वं कथयति विभागो विभक्तमिति मूले उक्तं खलु। विभागः विभक्तम् इति कथयति। भावे तप्रत्ययाश्रयणात् इति भावः इति। यतश्च निर्धारणम् इत्यनुवर्तते। निर्धारणावधिभूतानां मनुष्यादीनां निर्धार्यमाणानां द्विजानां च सामान्यात्मना अभेदो विशेषात्मना भेदश्च स्थितः। पुनः पठामः पङ्क्तिं। निर्धारणावधिभूतानां मनुष्यादीनां निर्धार्यमाणानां द्विजादीनां च। एवं खलु? मनुष्यादिषु एव द्विजादीनाम् अस्माभिः निर्धारणं दृष्टं खलु गते उदाहरणे। कथयति सामान्यात्मना अभेदः विशेषात्मना भेदश्च स्थितः। सामान्यात्मना तु सर्वत्र अभेदः, सर्वे मानवाः, परन्तु विशेषात्मना कश्चन भेदः वर्तते। एते मानवाः वर्तन्ते, मानवसमुदायः वर्तते। अत्र यः ब्राह्मणः वर्तते सः ब्राह्मणः श्रेष्ठः वर्तते। क्षत्रियश्चेत् बलिष्ठः वर्तते। वैश्यश्चेत् सम्पन्नः वर्तते। शूद्रश्चेत् उत्तमः सेवकः वर्तते इति एवं रीत्या कथयति। एवञ्च निर्धारणे सर्वत्र कथञ्चित् भेदस्य सत्त्वात् विभक्तः इत्यनेन भेदः एव विभक्ते इत्यनेन भेदे एव इत्यर्थः विवक्षितः वर्तते। ततश्च यत्र निर्धारणावधेः निर्धार्यमाणस्य च भेदः एव, निर्धारणावधेः निर्धार्यमाणस्य च भेदः एव भवति, न तु केनाप्युपात्तरूपेण अभेदः, तत्रैव अस्य प्रवृत्तिरिति अभिप्रेत्याह निर्धार्यमाणस्य इति। सूत्रार्थे कश्चन विशेषः अत्र वर्तते। सः विशेषः अस्माभिः अत्र ज्ञेयः वर्तते इति कृत्वा वदन्नस्ति ग्रन्थकारः। कथयति निर्धार्यमाणस्य इति कथयति। निर्धारणावधेः इति शेषः। यतश्च निर्धारणमित्यनुवर्तते। तत्पूर्वमपि उक्तम्। इत्यनुवृत्तेः कथयति अत्र धर्मवत्वबोधनमेव न तु समुदायात् एकदेशस्य अंशः विवक्षितः असम्भवात् इति अभिप्रेत्य उदाहरति। कोऽर्थः? नाम अवधिव्यावृत्य धर्मवत्वबोधनमेव अत्र वर्तते। समुदायात् एकदेशस्य इति एतादृशः अंशः यथा गते सूत्रे आसीत् तथा न अत्र विवक्षितं वर्तते। कुतः? असम्भवात्। तादृशः सम्भवः अत्र सूत्रस्य अर्थानुरूपं न सम्भवति इति। यतः तादृशलक्ष्यविशेषं पुरस्कृत्य सूत्रारम्भः अयं कृतः वर्तते इति भावः। उदाहरति। किम् उदाहरति? माथुरा इति मूले द्रष्टव्यम्। किमुक्तम्? माथुराः पाटलिपुत्रकेभ्य आढ्यतराः इत्यस्ति।
माथुराः ये वर्तन्ते ते पाटलिपुत्रकेभ्यः आढ्यतराः वर्तन्ते इति भावः। कथयति अवधित्वं पञ्चम्यर्थः। एवं खलु केभ्यः आढ्यतरः पाटलिपुत्रकेभ्यः। तर्हि अवधिभूताः अत्र पाटलिपुत्रकाः वर्तन्ते इति भावः। पञ्चम्या ये ज्ञायन्ते इति भावः। कथयति माथुरदेशीयाः माथुरदेशीयाः पाटलिपुत्रदेशीयापेक्षया अतिशयेन आढ्याः इत्यर्थः। सम्यक् कथयति अत्र माथुरदेशीयत्वपाटलीपुत्रदेशीयत्वयोः गोत्वाश्वत्ववत् विरोधात् कथञ्चिदपि तद्रूपेण न अभेदः इति निर्धारणावधेः पञ्चमीति भावः। अभेदो न भवति, अतः प्रकृते पञ्चमी विभक्तिः उच्यते। न तदर्थम् अत्र विशेषेण सूत्रमिदम् आरभ्यते। पञ्चमी विभक्ते विभागो विभक्तं निर्धार्यमाणस्य यत्र भेदः एव तत्र पञ्चमी स्यात्। तर्हि पश्यन्तु अत्र निर्धार्यमाणाः वर्तन्ते के माथुराः। केभ्यः भिन्नाः ते पाटलिपुत्रकेभ्यः। अतः अत्र सर्वथा भेदः एव वर्तते। ते आढ्यतराः वर्तन्ते के माथुराः। केभ्यः अवधिभूताः के वर्तन्ते पाटलिपुत्रकाः तेभ्यः इति भावः। अतः गतसूत्रे तथा नासीत्। गतसूत्रे तु मानवेषु एव कश्चन मानवविशेषः चीयते स्म अस्माभिः तस्य श्रेष्ठ्यादिकं पुरस्कृत्य। अत्र तु कश्चन भेदः वर्तते इत्युच्यते। माथुराः केचन भिन्नाः, पाटलिपुत्रकाः केचन भिन्नाः। ते माथुराः पाटलिपुत्रकेभ्यः अपेक्षया आढ्यतराः वर्तन्ते इति कश्चन सूक्ष्मः भेदः अत्र वर्तते इत्यस्ति। अतः एतादृशे विभागे कर्तव्ये अपि तत्र अस्माभिः पञ्चमी क्षन्तव्यः सत्यं पञ्चमी विभक्तिः प्रयुज्यते इत्यस्ति। यद्यपि अत्र पक्षे षष्ठी वा सप्तमी वा इति एवं किमपि नास्ति, परन्तु कश्चन निर्धारणप्रसङ्गः अत्र वर्तते। अतः निर्धारणमादौ बोधयित्वा अथवा यतश्च निर्धारणम् इति सूत्रे निर्धारणपदार्थं सम्यक् ज्ञापयित्वा तत्सम्बन्धीनि उदाहरणानि अपि उक्त्वा सूत्रार्थ अनुवर्तनादि आनुकूल्यं पुरस्कृत्य प्रकृते तत्र षष्ठी नैव तन्नाम पञ्चमी विभक्तिः भवति। अन्यथा अत्र इत्थं न शङ्कनीयं यत् केवला पञ्चमी विभक्तिः अत्र विधीयते। भोः एषा पञ्चमी विभक्तिः एव वक्तव्या चेत् पञ्चमी प्रकरणे खलु वक्तुं शक्यते स्म, अत्र आगत्य कुतः उच्यमानः वर्तते इति भावः। अतः बहुविधसौकर्यं प्रकरणं सन्दर्भं नाम निर्धारणसन्दर्भं च वीक्ष्य अत्रैव इदं सूत्रं वक्तुम् उचितं दृष्टम्, अतः अत्रैव उक्तं सम्यक् इत्यस्ति। ततः अग्रे अग्रिमं सूत्रं भवति। व्याख्याता कथयति साधुनिपुणाभ्यां मूले पश्यामः चेत् साधुनिपुणाभ्यामर्चायां सप्तम्यप्रतेः इति इत्यस्ति। 43 सूत्रं भवति। सूत्रस्य पदच्छेदमादौ पश्यामः। साधुनिपुणाभ्याम् इत्यस्ति। इदं पञ्चमी विभक्तेः द्विवचनान्तं वर्तते। अर्चायाम् इदञ्च सप्तम्यन्तं वर्तते। सप्तमी विभक्तेः एकवचनान्तं वर्तते। सप्तमी इति प्रथमान्तं भवति। अप्रतेः इति षष्ठ्यन्तं भवति। षष्ठीविभक्तेः एकवचनान्तं भवति। कोऽर्थः मूले पश्यन्तु। आभ्यां योगे सप्तमी स्यात् अर्चायां साधु अपि च निपुण
इति एतत् शब्दद्वये योगे सप्तमी विभक्तिः भवति, परन्तु अर्चार्थः तत्र गम्यमानः स्यात् इति इत्यस्ति। न तु प्रतेः योगे तु इदं न भवति इति भावः। कथयति व्याख्याता शेषषष्ठ्यपवादः मातरि साधुरिति इत्युच्यते। कथयति हितकारी इत्यर्थः। एवं खलु, तर्हि सप्तमी वर्तते साधुयोगे, सप्तमी विभक्तिः वर्तते। अर्चार्थः अत्र गम्यमानः अस्ति। साध्वसाधुप्रयोगे च इत्यत्र तु अनर्चार्थे अपि भवतु इत्येतदर्थं तत्र उक्तम्। अत्र तु अर्चार्थः वर्तते। कथयति आभ्यां नैव उदाहरणम् उक्तं खलु, मातरि साधुर्निपुणो वा इति। मातरि साधु नाम हितकारी, एवं मातरि निपुणः इति च प्रयोगः भवति। निपुणो वेति कथयति मातरि कुशलः इत्यर्थः। तर्हि कीदृशं कुशलं तत्र विवक्षितं? कथयति शुश्रूषायामिति शेषः। शुश्रूषादिषु कुशलः इति भावः। एवं खलु। ततः कथयति निपुणो राज्ञ इति। साधुशब्दप्रयोगे तु अर्चां विना अपि सप्तमी भवति भवत्येव। साधुशब्दप्रयोगे तु अर्चां विना अपि किमस्ति सप्तमी भवत्येव। साध्वसाधुप्रयोगे च इत्युक्तेः। एवं खलु। इह साधुग्रहणं तु अर्चायां प्रत्यादियोगे सप्तमी निवृत्त्यर्थम् इत्येतदर्थम्। एवं प्रत्यादियोगे सप्तमी निवृत्त्यर्थम् इति कथयति। आदिशब्देन किं गृहीतं वा इति तु द्रष्टव्यं। मूले तु अप्रतयः इत्येव दृश्यते। वार्तिकम् अत्र अस्ति वा इति। वार्तिकमस्ति, परन्तु प्रत्युदाहरणम् अस्माभिः दृष्टमेव खलु। किम् अर्चायां किं निपुणो राज्ञः भृत्यः। राज्ञः भृत्यः निपुणः वर्तते। अत्र अर्चार्थः नास्ति, सामान्येन तत्त्वकथनं उच्यते। कथयति इह तत्त्वकथने तात्पर्यं नाम अयं निपुणः वर्तते राज्ञः भृत्यः। एवं खलु। अत्र अर्चादिविषयः नास्ति। इदानीम् अत्र वार्तिकं वर्तते। अप्रतयः इति न वक्तव्यं। किं वक्तव्यं? व्याख्याता इङ्गितं करोति अप्रत्यादिभिरिति। मूले पश्यन्तु, अप्रत्यादिभिरिति वक्तव्यम् इति कथयति। अप्रति इति न, अत्र अन्येपि शब्दाः वर्तन्ते, प्रति परि अनु एतेपि वर्तन्ते इति भावः। अतः अप्रत्यादिभिः इति वक्तव्यं, नाम प्रत्यादियोगे न इति भावः। कथयति प्रति परि अनु एतैः योगे सति साधुनिपुणाभ्यां योगे अपि न सप्तमी इति भावः। साधुनिपुणाभ्यां योगे अपि सप्तमी न भवति इति भावः इत्युच्यते। अतः किमुदाह्रियते? साधुर्निपुणो वा मातरं प्रतिपरि अनु वा। एवं खलु। साधुः निपुणः वा मातरं प्रतिपरि अनु वा इत्यस्ति। मानव तर्हि प्रकृते तद् प्रत्यादिनां योगे द्वितीया विभक्तिः अत्र। मातरं प्रति, मातरम् अनु, मातरं परि। तर्हि अत्र किं कर्मप्रवचनीयत्वं पुरस्कृत्य द्वितीया भवेत् वा इत्येव भाति। यत् प्रतिशब्दयोगे चेत् द्वितीया अभितः परितः समयानिकषा हा प्रतियोगे वित्येनेनापि सिद्ध्यति मानवः। परन्तु प्रकृते तु तत्र नाम परि अनु इति आभ्यां योगे कथं द्वितीया साधनीया चेत् कर्मप्रवचनीयं किमपि अत्र वक्तव्यं खलु। कर्मप्रवचनीयं वक्तव्यं चेत् तर्हि तत्र सः अर्थः तानि निमित्तानि लक्षणे तम्भूताख्यानभागवीपिसादुर्वः इत्यादिकं द्रष्टव्यम्। अन्यथा प्रतियोगे तु द्वितीया सिद्ध्यति, परन्तु परि अनुयोगे द्वितीया मातरम् इत्यत्र साधनीया खलु। सः अस्ति विषयः। अतः भवतु नाम द्वितीया तु साधयितुं शक्यते, परन्तु प्रकृते
एतेषां प्रत्यादीनां योगे प्रत्यादयः शब्दाः यदि वर्तन्ते तर्हि साधुनिपुणशब्दयोगे सति तत्र द्वितीया विभक्तिः सप्तमी विभक्तिः न भवति, अपि तु द्वितीया विभक्तिः एव भवति इति भावः। सम्यक् इति कश्चन विशेषः एतत् सूत्रगतः भवति। अग्रिमं सूत्रम् अधुना पश्यामः। अग्रे सूत्रं वर्तते प्रसितोत्सुकाभ्यां तृतीया च। व्याख्याता कथयति प्रसितोत्सुकाभ्यां, तत्र पदपरिचयं पश्यामः। प्रसितोत्सुकाभ्याम् इति तत्र तृतीया विभक्तेः नैव पञ्चमी विभक्तेः द्विवचनं खलु इदं भवेत्। किं प्रसितोत्सुकाभ्यां नैव पञ्चम्यन्तं नास्ति, तृतीयान्तमेव अस्ति। पश्यामः। प्रसितोत्सुकाभ्यां प्रसितोत्सुकाभ्यां योगे तृतीया विभक्तिः एवं तर्हि तृतीया योगे तृतीया विभक्तिः भवति। तथा चेत् प्रसितोत्सुकाभ्याम् इति अस्मात् पदात् तृतीयैव विभक्तिः वर्तते इति भावः। सम्यक्। तृतीयाति प्रथमान्तं च इति अव्ययपदं भवति इति उक्तमेव। सम्यक्। प्रकृते साधुनिपुणाभ्यामर्चायां सप्तम्यप्रतेः इत्यस्मात् सूत्रात् सप्तमी इत्यनुवर्तते। सम्यक्। व्याख्याता कथयति तत्परे प्रसितासक्ताविष्टार्थोद्युक्त उत्सुकः इत्यमरः इति कथयति। वैषयिकाधिकरणत्वे सप्तम्यामेव प्राप्तायामिदं वचनं। कोऽर्थः? आभ्यां योगे तृतीया स्यात् चात् सप्तमी प्रसिद्धशब्दस्य तत्र उत्सुकः इत्यपि अर्थः भवति। तत्र तत्परे प्रसिदादि इति कोश वचनम् उक्तम्। तत्र उभयोः समानः एव अर्थः ज्ञायते कोशं दृष्ट्वा। तथापि किमुच्यते चेत् प्रकृते द्वयोः योगे एव तत्र तृतीया विभक्तिः सप्तमी विभक्तिः च अपेक्षिता। अन्ये वा प्रसितार्थकाः अथवा उत्सुकार्थाः भवन्ति यदि, तेषां योगे तु एषा व्यवस्था न भवति इति भावः। सम्यक् भवतु। तर्हि उदाहरणं द्रष्टव्यं। प्रसितः उत्सुकः वा हरिण हरौ वा इत्यस्ति भावः। एवं खलु? नाम हरेः कृते उत्सुकः वर्तते अथवा तत्परः वर्तते अथवा अनुरक्तः वर्तते हरौ इति भावः अस्ति इति सूत्रस्यास्य उदाहरणं भवति। तर्हि हरिणा इति तृतीया अपि वर्तते, पश्यन्तु। हरौ इति सप्तमी अपि वर्तते इति भावः। इति एतावानेव विशेषः एतत् सूत्रगतोपि भवति। इदानीम् अग्रिमं सूत्रमत्र पठनीयं वर्तते। तस्य ईषदिव आरम्भं कुर्मः। तत्रत्याः अन्ये च विशेषाः अग्रिमे पाठे ज्ञास्यन्ते। सूत्रं वर्तते नक्षत्रे च लुपि। नक्षत्रे इति सप्तम्यन्तं वर्तते, च इति अव्ययपदं वर्तते, लुपि इति अपि सप्तम्यन्तं वर्तते, सप्तमी विभक्तेः एकवचनान्तं वर्तते। सम्यक्। लुप इति शब्दस्य अस्तु। नक्षत्र इत्यनन्तरं प्रकृत्यर्थे सति इत्यर्थः। सूत्रे नक्षत्रे प्रकृत्यर्थे सति एवं रीत्या तत्र कथनीयम् इति भावः। तदेव च सूत्रार्थकरणसन्दर्भे अपि उक्तं वर्तते खलु। सम्यक्। अत्र किं किम् अनुवर्तते इति चेत्
प्रसिद्धौ सुखाभ्यां तृतीया च इत्यतः तृतीया इत्यनुवर्तते। साधुनिगुणाभ्यां रचायां सप्तमी प्रथय इत्यतः सप्तमी इत्यनुवर्तते। सप्तम्यधिकरणे च इत्यतः प्लुतगत्या अधिकरणे इति च अनुवर्तते। सम्यक् तत् कथयिष्यति, अग्रे सर्वं कथयिष्यति। वयम् इतोपि अग्रिमं विशेषम् अग्रिमे पाठे एव अत्र द्रक्ष्यामः। अद्यतनपाठः अत्रैव उपसंह्रियते। मङ्गलं कुर्मः। मुनित्रयं नमस्कृत्य सूक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। एवञ्च कारकप्रकरणस्यास्य अयम् अस्माकं क्रमे 38 पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः।